श्रीगुरुभ्यो नमः। महाभाष्ये पस्पशाह्निकं पठामः। तत्र त्रयोदश प्रयोजनानि इति तद्विषये पठितुम् आरब्धवन्तः। इतः पूर्वं यस्तु प्रयुङ्क्ते कुशलो विशेषे इति तस्य अर्थः वर्णितः। तदनन्तरं अविद्वांसः प्रत्यभिवादे नाम्नो येन प्लुतिं विदुः इति तत् पाठितं। प्रत्यभिवादनसमये कश्चन अभिवादं करोति, तं प्रति आशीर्वादः उच्यते, तदेव प्रत्यभिवादनम् इति उच्यते। प्रत्यभिवादनसमये यः नमस्कर्ता विद्यते, नमस्कर्त्रा अभिवादने यत् नाम उल्लिखितं तत् नाम प्लुतेन वक्तव्यं। प्रत्यभिवादनसमये प्रत्यभिवादे अशूद्रे इति तत्र प्रमाणम्। एवञ्च प्लुतेन सह प्रत्यभिवादनं कर्तुं यः न जानाति सः अविद्वान्। तद्विषये यः नाम प्लुतं वक्तुं न जानाति तस्मै केवलं नमस्कारः कार्यः, अभिवादनं न विधेयम् इति अस्ति। स्त्रीविषये यथा वा अभिवादननिषेधः, तद्वत् एतस्य अविदुषः विषयेपि अभिवादननिषेधः। एवञ्च यः व्याकरणं न जानाति सः प्रत्यभिवादने प्लुतं न जानाति। यदि प्लुतं न जानाति सः अविद्वान्। एवञ्च तद्विषये नमस्कारसमये अभिवादनं न कर्तव्यं। स्त्रीविषये यथा वा केवलं नमस्कारः क्रियते, अभिवादनं विना, तद्वदेव तद्विषये व्यवहर्तव्यम्। इत्युक्ते स्त्रीवत् सः गण्येत। यः अवैयाकरणः सः स्त्रीवत् गण्येत। अतः स्त्रीवत् मा भूम इत्यध्येयं व्याकरणम् इति तत्फलत्वेन उक्तं। ततः विभक्तिं कुर्वन्ति इति एकं प्रतीकम् उदाहृतं। पूर्णवाक्यम् एवमस्ति, याज्ञिकाः पठन्ति। याज्ञिकाः इत्युक्ते तत्र यज्ञप्रकरणे एवं मन्त्राः श्रूयन्ते इत्यर्थः। याज्ञिकाः पठन्ति। प्रयाजाः सविभक्तिकाः कार्याः इति अस्ति। अत्र यागविषये अस्माभिः बहु ज्ञेयं विद्यते, तथापि संक्षिप्य वदामि। तत्र यागेषु प्रधानतया त्रयः भागाः सन्ति इति वयं ज्ञातुं शक्नुमः। तत्र प्रधानं कर्म विद्यते किल, प्रधानकर्मकाण्डः सः याजः इत्युच्यते। तस्मात् पूर्वं यद्यत् कर्म क्रियते तस्य सर्वस्यापि कर्मकाण्डस्य प्रयाजः इति नाम। प्रधानस्य कर्मणः परिसमाप्त्यनन्तरं, विशिष्य पूर्णाहुत्यनन्तरं, यागे पूर्णाहुतिः दीयते किल, तत्समनन्तरं यद्यत् कर्म अनुष्ठीयते तत्सर्वम् अनुयाजः इत्युच्यते। एवञ्च अत्र प्रयाजाः सविभक्तिकाः कार्याः इति अस्ति। तर्हि प्रयाजः इति एकं प्रकरणं विद्यते किल, प्रधानयागात् पूर्वम् अनुष्ठेयत्वेन एतानि कर्माणि सन्ति इति यद्यद् निर्दिष्टं तत्सर्वं प्रयाजत्वेन स्वीकर्तव्यं। तस्मिन् प्रकरणे मन्त्राः सविभक्तिकाः कार्याः इति अस्ति। इत्युक्ते तत्र मन्त्राणाम् ऊहः कर्तव्यः। मन्त्राणाम् ऊहः क्रियते, तदानीं तत्तत् मन्त्रानुरोधेन तत्तत् देवतायाः नाम विद्यते किल, विभक्त्यन्तं तत् नाम उच्चारणीयं। तस्मिन् प्रकरणे या विभक्तिः उचिता विद्यते तथा विभक्तीनां प्रयोगः कर्तव्यः। विभक्तीनां प्रयोगः यदि कर्तव्यः तर्हि विभक्तिः नाम का इति ज्ञानम् आवश्यकं। विभक्तिः नाम का, प्रथमा विभक्तिः का, प्रथमा विभक्तेः स्वरूपं किं, प्रथमा विभक्तिः कथं वा परिणमते, स्त्रीलिङ्गविषये, पुल्लिङ्गविषये, नपुंसकलिङ्गविषये, अकारान्तविषये, इकारान्तविषये, प्रथमा विभक्तिः कथं, हलन्तविषये प्रथमा विभक्तिः कथं वा अस्ति इति तत् यदि ज्ञेयं तर्हि व्याकरणं पठनीयम्। एवञ्च इदं अनेन किं ज्ञायते, कश्चन वेदमधीत्य मम व्याकरण अपेक्षा एव नास्ति, अहं तावत् वेदान्नो वैदिकाः शब्दाः सिद्धाः लोकाच्च लौकिकाः इति इतः परम् आगमिष्यति। लोकप्रयोगात् लौकिकशब्दान् अहं ज्ञातुं प्रभवामि। तत्र वेदपाठात्
वेदेषु ये शब्दाः सन्ति तान् अहं जानामि। एवञ्च उभयविधोपि शब्दः मया ज्ञातः। अतः शब्दज्ञानार्थं व्याकरणाध्ययनं व्यर्थम् इति केचन चिन्तयन्ति। अतः विशिष्य तान् प्रति इत्युक्ते ये साक्षात् वेदमधीत्य यज्ञादिकं कर्तुं यज्ञे तावत् अथवा विवाहादिकं कृत्वा यज्ञेषु तद्भागं गृहीत्वा दक्षिणादिकं सम्पादयितुं ये इच्छन्ति तान् प्रति वदति आचार्यः महाभाष्यकारः। ननु तत्र यज्ञादिकं प्रति गमनार्थमपि व्याकरणम् आवश्यकं। यदि व्याकरणं न जानासि तर्हि विभक्तिज्ञानं न भवति। तत्र प्रयाजमन्त्राः सविभक्तिकाः कार्याः इति अस्ति तस्मिन् प्रकरणे याज्ञिकप्रकरणे। तर्हि विभक्तिज्ञानार्थं प्रथमं व्याकरणम् अधीत्य तदनन्तरमेव यागं प्रति गन्तुम् उचितम् इति तं प्रति निर्दिशति। प्रयाजाः सविभक्तिकाः कार्याः, प्रयाजमन्त्राः इत्यर्थः। सविभक्तिकाः इत्युक्ते तत्तत् विभक्तिप्रत्यये विशिष्टत्वेन प्रयाजमन्त्राः अस्माभिः कर्तव्याः। तर्हि विभक्तिज्ञानम् आवश्यकं। विभक्तिज्ञानं तावत् व्याकरणाधीनम् इत्यर्थः। न च अन्तरेण व्याकरणम् इत्युक्ते व्याकरणं विना प्रयाजप्रकरणे विद्यमानाः मन्त्राः सविभक्तिकाः कर्तुं न शक्याः। तान् मन्त्रान् सविभक्तिकान् कर्तुं न शक्नोति अयं। किं कारणं? व्याकरणज्ञानं नास्ति। अतः विभक्तिं कुर्वन्ति। अनेन किं व्याकरणम् अध्येयमिति। व्याकरणाध्ययनस्य किं फलं? तत्र विभक्तिज्ञानं। ज्ञानस्य किं फलं? बहुफलं विद्यते। विभक्तिज्ञानमपि अन्यतमं फलं। विभक्तिज्ञानेन किं भवति? प्रयाजेषु तान् मन्त्रान् सविभक्तिकान् कर्तुम् अयं शक्नुयात्। यदि तथा शक्नुयात् तर्हि यागं गन्तुम् अयं शक्नुयात्, यागे अन्वेतुं शक्नुयात्। एवञ्च इदमपि फलम् इति तदर्थम् इदं वाक्यम् अयं मन्त्रः उद्धृतः। विभक्तिं कुर्वन्ति याज्ञिकाः पठन्ति प्रयाजा सविभक्तिकाः कार्याः इति। न चान्तरेण व्याकरणं प्रयाजाः सविभक्तिकाः शक्याः कर्तुं विभक्तिं कुर्वन्ति। तदनन्तरं यो वा इमाम् इति प्रतीकः। यो वा इमां पदशः स्वरशः अक्षरशः वाचं विदधाति सः आर्त्विजीनः भवति इति एवं एकः मन्त्रः। इत्युक्ते अहं तावत् ऋत्विक् भविष्यामि। वेदमधीत्य तत्र गार्हस्थ्यं परिगृह्य अहं यज्ञं करोमि। तत्र यज्ञे भागग्रहणेन अहं दक्षिणादिकं सम्पादयितुं शक्नोमि इति चेत् वदति न कः ऋत्विक् भवितुम् अर्हति इति इदं वाक्यं बोधयति, अयं मन्त्रः बोधयति। यः सामान्यतया अहं लोकव्यवहारेण लौकिकं शब्दं जानामि, वेदव्यवहारेण वेदपाठेन वेदाध्ययनेन तत्र विद्यमानान् शब्दान् सर्वान् अपि जानामि इति चेत् तत् न पर्याप्तं। कश्चन यः आर्त्विजीनः भवितुम् इच्छति इत्युक्ते ऋत्विक् भवितुम् इच्छति सः कीदृशः स्यात्? पदज्ञानं स्यात्। ननु पदज्ञानं मम अस्ति इति चेत् न तावता अलं। स्वरशः तत्र एकैकस्मिन् अपि पदे के स्वराः सन्ति इत्युक्ते तत्र अज्वर्णाः ये हल्वर्णाः ये इति ज्ञानं स्यात्। अथवा स्वरज्ञानमपि स्यात्। स्वरज्ञानम् इत्युक्ते तत्र उदात्त अनुदात्त स्वरितरूपस्वरज्ञानं तदपि अनेन प्राप्तुं शक्नुमः। अतः स्वरशः अक्षरशः वाचं विदधाति इत्युक्ते एकैकां वाचम् एकैकस्मिन्नपि पदे एतावन्ति अक्षराणि सन्ति, एतानि अक्षराणि इति सम्यक् यदि ज्ञानं स्यात् तर्हि तदानीमेव सः ऋत्विक् भवितुम् अर्हति। इत्युक्ते यथा कथञ्चित् वेदम् अधीतवान् तत्र अयं तावत् घोषः अथवा अघोषः इति पृष्टे तस्य सम्यक् ज्ञानं नास्ति इत्युक्ते सः ऋत्विक् भवितुं नार्हति। यो वा इमां वाचं पदशः स्वरशः अक्षरशः विदधाति इत्युक्ते वाक्यं विद्यते, वाक्येषु यानि पदानि सन्ति इति पदज्ञानम् आवश्यकं। पदशः इति उक्तवान्। तर्हि पदं नाम किम् इति आकाङ्क्षा भवेत्। तदानीं सुप्तिङन्तं पदं। सुप्तिङन्तम् इत्युक्ते सुप् नाम किम् इति जिज्ञासा। तदानीम् एते सुप्रत्ययाः इति वक्तव्यं। तिङन्तम् इत्युक्ते तिङ्प्रत्ययाः के इति जिज्ञासा।
तर्हि एते एते तिङ्प्रत्ययाः इति वक्तव्यं। तर्हि व्याकरणम् आवश्यकम् इति वदति। पदशः स्वरशः अक्षरशः वाचं विदधाति सः अर्त्विजीनः भवति, स एव ऋत्विक् भवितुम् अर्हति। आर्त्विजीनाः स्याम, तर्हि यदि वयम् आर्त्विजीनाः स्याम इति इच्छा विद्यते तर्हि व्याकरणाध्ययनम् अनिवार्यं। व्याकरणं यः अधीतवान् स एव ऋत्विक् भवितुम् अर्हति। एवञ्च व्याकरणाध्ययनस्य तत्र ऋत्विक्त्वमपि प्रयोजनं विद्यते। यो वा इमां पदशः स्वरशोऽक्षरशो वाचं विदधाति स आर्त्विजीनो भवति, आर्त्विजीना स्यामेत्यध्येयं व्याकरणं यो वा इमां ततः चत्वारि इति गृहीतं। तत्र त्रयोदशप्रयोजनविवरणवेलायां चत्वारि इत्येव उक्तं। चत्वारि इत्यस्य तावत् तत्र द्वयोः मन्त्रयोः चत्वारि चत्वारि इति पदं विद्यते। एवञ्च चत्वारि इति शब्देन प्रथमं चत्वारि शृङ्गा इति अयमपि मन्त्रः उद्दिष्टः। तद्वत् चत्वारि वाक् परिमितापदानि इति समनन्तरः अपि मन्त्रः उद्दिष्टः। इदानीं प्रथममन्त्रस्य अर्थं विवृणोति। चत्वारि शृङ्गा त्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभो रोरवीति महोदेवो मर्त्यागुम् आविवेश इति। अत्र सामान्यतया यदि पश्यामः तत्र महोदेवः इत्युक्ते महान् कश्चन देवः। मर्त्यान् आविवेश, मर्त्याः इत्युक्ते मनुष्याः, मनुष्याणां शरीरेषु सः देवः प्रविष्टवान्, आविवेश प्रविवेश। महान् देवः मर्त्यान् आविवेश। सः महादेवः कथम् अस्ति? वृषभः अस्ति इत्युक्ते वृषभसदृशः इति तथा वर्णितं। रोरवीति इत्युक्ते शब्दं करोति, वृषभः शब्दं करोति किल। त्रिधा बद्धः, यदि वृषभः तर्हि सः बद्धः एव स्यात्। लौकिकः वृषभः गळे बद्धः, अयं तावत् देवः त्रिधा बद्धः इति त्रिषु स्थानेषु बद्धः अस्ति अयम्। एवञ्च लोकविलक्षणः अयं वृषभः। सप्तहस्तासः अस्य देवस्य वृषभतुल्यस्य अथवा वृषभरूपस्य अस्य देवस्य हस्तासः इत्युक्ते सप्तहस्ताः सन्ति अस्य। द्वे शीर्षे इत्युक्ते द्वे मस्तके स्तः। तदनन्तरं त्रयो अस्य पादाः तावत् त्रयः पादाः सन्ति। चत्वारि शृङ्गाः, शृङ्गानि तावत् चत्वारि सन्ति इत्युक्ते कोऽपि देवः सः महान् देवः इति वेदः उद्घोषयति। सः देवः वृषभस्वरूपी विद्यते इत्यपि निर्दिशति। परन्तु तस्य वृषभस्य वृषभापेक्षया सः महादेवरूपः वृषभः विलक्षणः विद्यते। लोके वृषभः एकस्मिन्नेव स्थाने बद्धः, अयं त्रिषु स्थानेषु बद्धः। लोके वृषभस्य चत्वारः पादाः, अस्य तावत् सप्तपादाः सन्ति। अस्य तावत् त्रयः पादाः सन्ति। लोके वृषभस्य सप्तहस्ताः सन्ति, अस्य तावत् लोके वृषभस्य द्वौ एव हस्तौ स्तः, अस्य सप्तहस्ताः सन्ति। वृषभस्य एकमेव शीर्षम्, अस्य द्वे शीर्षे। वृषभस्य द्वे एव शृङ्गे, अस्य तावत् चत्वारि शृङ्गानि इति। किमेतत् विलक्षणतया इत्युक्ते वस्तुतः एवं कोऽपि देवः भवितुम् अर्हति वा? यदि तादृशः देवः स्यात् तर्हि तं द्रष्टुं लोकः इच्छेद्वा इत्येवं बहवः संशयाः भवेयुः। परन्तु भगवान् पतञ्जलिः वदति अनेन मन्त्रेण तत्र शब्दः एव प्रतिपादितः। शब्दः नाम कः? शब्दः देवत्वेन अत्र उक्तः। शब्दब्रह्म इति वदामः। एवञ्च शब्दः देवः अस्ति। शब्ददेवस्य वर्णनं कृतम्। इदानीं शब्दः अस्ति। शब्दः द्विविधः, नित्यः शब्दः, कार्यः शब्दः इति द्विविधः। नित्यः शब्दः नाम स्फोटः, तद् आरम्भे एव उक्तं। येन उच्चारितेन सास्ना लाङ्गूल ककुदखुर विषानिनां सम्प्रत्ययः भवति, सः शब्दः इति उक्तं किल। तेन अनुच्छेदेन, तेन लक्षणेन वर्णितः शब्दः नित्यशब्दः शब्दब्रह्म स्फोटः इत्युच्यते। अथवा प्रतीतपदार्थकः लोके ध्वनिः इत्युक्तं किल। तेन अनुच्छेदेन वर्णितः शब्दः कार्यशब्दः ध्वनिरूपः। एवञ्च अस्माकं व्याकरणे शब्दस्य द्वैविध्यमस्ति। तर्हि अस्य वृषभस्य द्वे शीर्षे इति उक्तं किल। एवञ्च शब्दः एव नित्यरूपः अपि अस्ति, अनित्यरूपः अपि अस्ति इति। नित्यत्वम् अनित्यत्वम् इति एतदुभयम् एतादृश नित्यत्व अनित्यत्व विशिष्टशब्दः इत्युक्ते नित्यत्वविशिष्टः शब्दः एकं शीर्षम्, अनित्यत्वविशिष्टः इत्युक्ते अनित्यरूपः एकः शब्दः एकं शीर्षम् इति। शब्दः तावत्
शब्दस्य तावत् द्वैविध्यं विद्यते, अतः द्वे शीर्षे इति उक्तं। तदनन्तरं चत्वारि शृङ्गाः इति उक्तं किल, तत् चत्वारि शृङ्गानि इत्युक्ते लोके वृषभस्य तथा न भवेत्, परन्तु व्याकरणशास्त्रे शब्दविषये वयं किं वदामः, नामाख्यात उपसर्गनिपाताः इति शब्दस्य चातुर्विध्यम्। इदानीं कः शब्दः इति पृष्टे अनित्यशब्दः विद्यते किल, ध्वनिरूपः शब्दः, तस्य तत्र नामशब्दाः इत्युक्ते सुबन्तानि पदानि, आख्यातशब्दः इत्युक्ते तिङन्तपदानि, उपसर्गाः इत्युक्ते प्रपरा इत्यादयः, निपाताः इत्युक्ते एतदन्ये इत्युक्ते चादयः इति सन्ति किल। एवञ्च एतानि चत्वारि शृङ्गानि इति वर्णितानि। एवञ्च अस्माकं व्याकरणशास्त्रे यः शब्दः विद्यते सः तस्य शब्दस्य चातुर्विध्यं विद्यते इति कारणात् तत् इत्युक्ते नाम आख्यात उपसर्ग निपातानि आदाय चतुर्विधत्वम् अस्ति इति कारणात् तादृश अंशमादाय तानि एव शृङ्गत्वेन अत्र रूपितानि चत्वारि शृङ्गाः। त्रयः अस्य पादाः इति उक्तं किल, तत्र त्रयः कालाः सन्ति, त्रीन् अपि कालान् बोधयितुम् अत्र लकाराः त्रेधा भिन्नाः सन्ति। एवञ्च त्रयः कालाः एव त्रयः अस्य पादाः इति पादत्वेन रूपिताः। द्वे शीर्षे इति तदुक्तं। सप्तहस्तासः इति व्याकरणशास्त्रे एव सप्तविभक्तयः सन्ति, एवञ्च सप्तविभक्तयः एव सप्तहस्तत्वेन रूपिताः। त्रिधा बद्धः इत्युक्ते उरसि कण्ठे शिरसि इति। इदानीं यदा यदा तावत् वयं वदामः तदानीं सा वैखरी वाक् इति उच्यते। वैखरी वाचः पूर्वं शब्दस्य तत्र शब्दस्य परा इति एका अवस्था, पश्यन्ति इति एका अवस्था, मध्यमा इति एका अवस्था, एवञ्च परा इति एका वाक्, पश्यन्ति इति एका वाक्, मध्यमा इति एका वाक्, एवञ्च अवस्थात्रयं विद्यते। वैखरी वाक्येव श्रुतिगोचरः। अस्माभिः यः ध्वनिः श्रूयते, यः तावत् श्रोत्रविषयः भवति, सः ध्वनिः वैखरी ध्वनिः, सा वाक् वैखरी वाक् इति उच्यते। एवञ्च तस्मात् पूर्वं तस्याः वाचः पूर्वं तावत् अवस्थात्रयं विद्यते शब्दस्य, मध्यमावस्था, तदनन्तरं पश्यन्ति इति अवस्था, परा इति अवस्था। एवञ्च तत् अवस्थात्रयम् एव मनसि निधाय किमुक्तं, त्रिधा बद्धः इत्युक्ते यदा कश्चन बद्धः अस्ति तदानीं कार्यं कर्तुं न प्रभवति। इयमपि वाक्, अयमपि ध्वनिः तत्र तिसृषु अवस्थासु बद्धः इत्युक्ते तदानीं सः श्रुतिगोचरः न भवति। परावस्थायां यः ध्वनिः तं ध्वनिं श्रोतुं कोऽपि न शक्नोति। पश्यन्त्यां यः ध्वनिः अस्ति तमपि ध्वनिं श्रोतुं कोऽपि न शक्नोति। मध्यमात्वेन यः ध्वनिः तमपि श्रोतुं न शक्नोति। एवञ्च त्रिधा बद्धः इत्युक्ते त्रिषु स्थानेषु सः सूक्ष्मः विद्यते। पश्यन्तु, अस्मिन् मन्त्रे यद्यदुक्तं तत्सर्वं शब्दविषये एव सम्यक् अन्वेति। तत्र अस्माकं व्याकरणे शब्दस्य तत्र ध्वनिरूपस्य शब्दस्य तद्वारा स्फोटरूपस्य शब्दस्यापि इति स्वीकर्तुं शक्नुमः। भवतु, तत्र ध्वनिरूपस्य शब्दस्य ये प्रकाराः, ये विभागाः, ये अंशाः वर्णिताः, उक्ताः, विहिताः, तान् सर्वान् विषयान्, अंशान्, विभागान् आधारीकृत्य एव वेदः एवं चत्वारि शृङ्गानि, त्रयः पादाः, द्वे शीर्षे, सप्तहस्ताः, त्रिधा बद्धाः इत्येतत् सर्वं वदति। एवञ्च एतत् सर्वं किं विषयकम् इत्युक्ते शब्दविषयकं। कीदृशशब्दविषयकम् इत्युक्ते व्याकरणप्रतिपादितशब्दविषयकं। तादृशशब्दमेव वृषभत्वेन विवृणोति अयं मन्त्रः। तर्हि व्याकरणशास्त्रप्रतिपाद्यत्वेन प्रतिपादितत्वेन यदि वयं शब्दं जानीमः तर्हि सः शब्दः अस्माकं एतादृशः स्यात्। एतादृशः इत्युक्ते शृङ्गचतुष्टयविशिष्टः, पादत्रयविशिष्टः, शीर्षद्वयविशिष्टः, सप्तहस्तविशिष्टः, तत्र त्रिषु स्थानेषु बद्धः सन् सः वृषभवत् प्रकाशते इति एवं वर्णितम् अनेन मन्त्रेण। तादृशमहादेवः वस्तुतः मर्त्याः इत्युक्ते मरणधर्माणः मनुष्याः, मनुष्याणां शरीरेषु देवः कदापि न प्रविशेत्।
परन्तु वेदमन्त्रः किं वदन्ति एतादृशः देवः इत्युक्ते अन्यः देवः नास्ति परन्तु एतादृशरूपविशिष्टः एतादृश इत्युक्ते शृङ्गचतुष्टयविशिष्टः इत्येवं वृषभरूपः यः देवः स एव महादेवः इतरदेवेभ्यः स एव महान् अस्ति सः किं कृतवान् वृषभः अस्ति वृषभस्सन् किं कृतवान् सः मनुष्यान् प्रविष्टवान् सः देवः कोऽपि अन्यः देवः मनुष्यान् न प्रविशेत् इति वदति तर्हि के ते मनुष्याः इत्युक्ते मनुष्याः मर्त्याः मरणधर्मान् प्रवेष्टुं कोऽपि देवः न इच्छेत् अयं देवः एवम् ऐच्छति इत्युक्ते यः व्याकरणम् अधीतवान् व्याकरणम् अधीत्य शब्दस्य एतादृशं रूपं विद्यते इति ज्ञातवान् तस्य सः शब्दः वृषभः अस्ति वृषभः नाम वर्षति इति वृषभः इत्युक्ते सम्यक् सः व्यवहर्तुं शक्नोति एवञ्च सम्यक् वाचं सम्यक् वक्तुं सः शक्नुयात् तेन वाचा तया वाचा सर्वमपि प्राप्तुं शक्नुयात् एवञ्च सा एव वाक् स एव शब्दः वर्षति इति कारणात् व्याकरण अध्ययनेन व्याकरणद्वारा परिज्ञातः शब्दः प्रयोगद्वारा सम्यक् सर्वं प्रयच्छति इति कारणात् स एव वृषभत्वेन वर्णितः अतः तादृशः सः महादेवः सन् वैयाकरणस्य शरीरं प्रविशति वैयाकरणं प्रविशति तर्हि महान् देवः मां प्रविशेत् इति यदि इच्छा तव स्यात् तर्हि व्याकरणाध्ययनं कुरु इति सारभूतः अर्थः चत्वारि शृङ्गा त्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरोरवीति महोदेवो मर्त्यागुम् आविवेश चत्वारि शृङ्गानि नाम किं नाम शृङ्गानि पदजातानि पदसमूहः के ते कानि तानि पदानि इत्युक्ते नामपदानि सुबन्तपदानि आख्यातपदानि तिङन्तपदानि उपसर्गपदानि उपसर्गानामपि सुबन्तत्वात् पदत्वम् अस्ति अतः परन्तु उपसर्ग इतर सुबन्तेभ्यः वैलक्षण्यं विद्यते इति कारणात् उपसर्गानां पृथक् निर्देशः निपाताश्च निपाताः अपि सुबन्ताः एव तथापि उपसर्गापेक्षयापि ते विलक्षणाः इति वैशिष्ट्यं बोधयितुं पृथक् निर्दिष्टम् एवञ्च नामाख्यातपद निपातरूप पदजातानि एव चत्वारि शृङ्गानि सन्ति कस्य अस्माकं शब्दवृषभस्य त्रयो अस्य पादाः त्रयः कालाः के ते कालाः भूतभविष्यद्वर्तमानाः कालाः ते कालाः अस्य शब्दवृषभस्य पादाः पादरूपेण सन्ति द्वे शीर्षे तत्र शीर्षद्वयं द्वौ शब्दात्मानौ शब्दस्य आत्मा शब्दः इति एकः तस्य आत्मद्वयम् एकः आत्मा तावत् नित्यरूपः आत्मा अन्यः आत्मा तावत् अनित्यरूपः आत्मा एवञ्च नित्य अनित्यरूप शब्दद्वयमपि आहृत्य एकशब्दत्वेन वयं व्यवहरामः एवञ्च द्वे शीर्षे द्वौ शब्दात्मानौ शब्दस्य आत्मानौ शब्दब्रह्म तस्य आत्मत्वेन तत्र द्वौ स्तः नित्यः कार्यश्च इति तदनन्तरं सप्तहस्तास एवञ्च एतदुभयात्मकः अन्यः कश्चन शब्दः नित्यस्फोटात्मकः अनित्यध्वन्यात्मकः एकः शब्दः स एव देवः द्वे शीर्षे द्वौ शब्दात्मानो नित्यः कार्यश्च सप्तहस्तासः अस्य सप्तविभक्तयः त्रिधा बद्धः त्रिषु स्थानेषु बद्धः उरसि कण्ठे शिरसि वृषभः किमर्थं शब्दः वृषभत्वेन निरूपितः इत्युक्ते वर्षणात् सर्वं वर्षति किल यदा तावत् तत्र सुष्ठु एकां वाचं वयं वदामः तर्हि सा वाक् कामान् तावत् प्रतिपादयति अस्माकम् इच्छा शब्दद्वारा प्रतिपाद्यते तदनन्तरम् इच्छायाः पूर्तिः भवति एवञ्च शब्दः एव इच्छापूर्तिविषये शब्दः एव प्रथमः अस्ति वृषभः रोरवीति इत्युक्ते शब्दं करोति वृषभः शब्दं करोति लौकिकः शब्दः कदाचित् शब्दं न कुर्यात् परन्तु ध्वनिशब्दः अयं तावत् व्याकरणशास्त्रप्रतिपाद्यमानः शब्दः किं करोति सदा रोरवीति शब्दं करोति रोरवीति इति कुत एतत् रोरवीति इत्यस्य शब्दं करोति इति कथं वा व्याख्या त्वया कृता इत्युक्ते रौतिः शब्दकर्मा तत्र रुधातुः तावत् शब्दकर्मा अस्ति एवञ्च शब्दवाचकः रु शब्दे इत्येव धातुः रौतिः शब्दकर्मा
महोदेवो मर्त्यागुम् आविवेश अस्य तावत् महोदेवः नाम महान् देवः कः शब्दः मर्त्यान् आविवेश मर्त्याः के मरणधर्माणः इत्युक्ते तत्र मरणशीलाः तत्र मरणम् अवश्यं भविष्यति एतेषाम् इति तात्पर्यं मरणधर्माणः के ते मनुष्याः तान् आविवेश तर्हि महता देवेन नः साम्यं यथा स्यात् महान् देवः मां प्रविशेत् अथवा महता देवेन साकं मम साम्यं यदि स्यात् तर्हि किं कर्तव्यं व्याकरणम् अध्येयं यद् साम्यं स्यादिति यथा स्यात् इति अध्येयं व्याकरणम् इति एकं प्रयोजनं चत्वारि इत्युक्ते चत्वारि इति पदेन अन्योपि मन्त्रः अस्ति चत्वारि वाक् परिमितापदानि तानि विदुर्ब्राह्मणा ये मनीषिणः गुहात्रीणि निहितानेङ्गयन्ति तुरीयं वाचो मनुष्या वदन्ति अत्र पुनः अपि चत्वारि इत्युक्ते चतस्रः वाचः सन्ति वाक् परिमितापदानि इत्युक्ते चत्वारि पदजातानि वाक् परिमितापदानि नाम पदजातानि कानि तानि पदजातानि कानि पदानि इत्युक्ते नामाख्यात उपसर्गनिपाताः पूर्वम् उक्तवत् एताः चतस्रः एव चत्वारि पदानि इति चत्वारि वाक् परिमितापदानि तानि विदुर्ब्राह्मणाः ये मनीषिणः एवञ्च एवं रीत्या वाक् तावत् चतुर्विधा अस्ति तां वाचम् इत्युक्ते चातुर्विध्यविशिष्टां वाचं ये विदुः ये ब्राह्मणाः मनीषिणः विदुः ये जानन्ति गुहात्रीणि निहितानेङ्गयन्ति तुरीयं वाचो मनुष्या वदन्ति तद्विषये अयं मन्त्रः वदति तानि विदुः ब्राह्मणाः ये मनीषिणः तां वाचं कः जानाति इत्युक्ते मनीषी एव जानाति मनीषिणः एव जानन्ति मनीषिणः नाम के इत्युक्ते वैयाकरणाः एव एवञ्च अयं मन्त्रः किं वदति इति पृष्टे तत्र चातुर्विध्य एतादृश नामाख्यात उपसर्गरूप चातुर्विध्य विशिष्टवाचं ब्राह्मणाः मनीषिणः एव जानन्ति मनीषिणः नाम के इत्युक्ते वदति मनसः ईशिनः मनीषिणः इति गुहात्रीणि निहितानेङ्गयन्ति इत्युक्ते गुहा नाम गुहायां त्रीणि निहितानि न इङ्गयन्ति न चेष्टन्ते न निमिषन्ति तुरीयं वाचः मनुष्याः वदन्ति तुरीयं वा एतद्वाचः यत् मनुष्येषु वर्तते इदानीं एवं रीत्या उक्तम् इदानीं नामाख्यात उपसर्गनिपाताः इति एवं चतुर्विधा अस्ति अन्यत् किम् इत्युक्ते परापश्यन्ति मध्यमा वैखरी इति विद्यते किल तत्र तुरीया वाक् इति या वैखरी वाक् विद्यते तामेव वाचं सर्वेपि वदन्ति सा एव वाक् मनुष्येषु वर्तते अन्यत् तृतीयं तावत् निहितम् अन्तः निहितं विद्यते कापि चेष्टा एव नास्ति कोऽपि न जानाति इति वदति मनसः ईशिनः मनीषिणः गुहात्रीणि निहितानेङ्गयन्ति गुहायां त्रीणि निहितानि न इङ्गयन्ति न चेष्टन्ते इत्युक्ते परां वाचं पश्यन्तीं वाचं मध्यमां वाचं वा कोऽपि न जानाति अतः ताः वाचः न चेष्टन्ते न निमिषन्ति तुरीयं वाचः मनुष्याः वदन्ति तुरीयं वा एतत् वाचः यत् मनुष्येषु वर्तते चतुर्थम् अत्र किं वैशिष्ट्यम् इत्युक्ते चतुर्विधामपि वाचं कः जानाति इत्युक्ते वैयाकरणाः एव जानन्ति ते एव वाचः एतत् चातुर्विध्यं जानन्ति तादृशप्राशस्त्यं वैयाकरणानां विद्यते तादृशप्राशस्य विशिष्टाः वयं भवेम इति यदि इच्छा तर्हि व्याकरणाध्ययनम् आवश्यकम् इति चत्वारि वाक् परिमितापदानि तानि विदुर्ब्राह्मणा ये मनीषिणः गुहात्रीणि निहितानेङ्गयन्ति तुरीयं वाचो मनुष्या वदन्ति इति समापयति श्रीगुरुभ्यो नमः।